पितुः बहुमानम्। पवनपुरनामके ग्रामे वेङ्कटेशः नाम कृषीवलः आसीत्। तस्य पुत्रः रङ्गनाथः। सः बहु श्रद्धया कृषिं कुर्वन् आसीत्। एकस्मिन् वर्षे वेङ्कटेशस्य केदारे माषधान्यस्य फलोदयः समृद्धः अभवत्। सस्येभ्यः धान्यानि पृथक्कृत्य गोणीषु पूरयित्वा तासां रक्षणार्थम् एकं भटं नियोजितवान् वेङ्कटेशः। धान्यं विक्रेतुम् इष्टवान् सः उत्तमस्य मूल्यस्य प्रतीक्षां कुर्वन् आसीत्। सप्ताहस्य अनन्तरं यदा सः गोणीनां गणनां कृतवान् तदा ज्ञातवान् यत् माषधान्ययुक्तं गोणीद्वयं न्यूनम् अस्ति इति। कथम् एतत् अभवत् इति वेङ्कटेशः भटं पृष्टवान्। कथम् अभवत् इति अहं न जानामि, परन्तु अहम् आरात्रि जागरूकतया एव आसम् इति भटः उक्तवान्। भटे विश्वासः अनुचितः इति मत्वा वेङ्कटेशः स्वपुत्रं रङ्गनाथम् एव रक्षणकार्ये नियुक्तवान्। तस्यां रात्रौ अपि एका धान्यगोणी अदृश्या जाता। इदानीमपि रक्षणव्यवस्था सम्यक् न जाता इति चिन्तितवान् वेङ्कटेशः। इतः परं किं करणीयम् इति यदा सः चिन्तनं कुर्वन् आसीत् तदा ईश्वरः नाम तस्य बन्धोः सेवकः कश्चित् कस्यचित् कार्यस्य निमित्तं वेङ्कटेशस्य गृहम् आगतवान्। ईश्वरः विश्वासार्हः सेवकः इत्येतं विषयं वेङ्कटेशः सम्यक् जानाति स्म। ईश्वरस्य आगमनकारणं ज्ञात्वा वेङ्कटेशः उक्तवान्, ईश्वर, भवतः स्वामिनः कार्यम् इदानीम् एव करणीयम् इति तु नास्ति। अतः भवान् कतिपयदिनानि अत्र एव स्थित्वा धान्यगोणीनां चोरस्य अन्वेषणे साहाय्यं करोतु इति ईश्वरः स्वसम्मतिं सूचितवान्। तद्रात्रौ धान्यरक्षणार्थम् ईश्वरः नियुक्तः। तथापि अपरस्मिन् प्रातःकाले धान्यगोणीषु एका गोणी न दृश्यते स्म। आश्चर्यम् अनुभवन् वेङ्कटेशः ईश्वरं पृष्टवान्, किं भोः, अद्यापि चौर्यम् अभवत् खलु? अत्र गोणीनां समीपे स्थितानि पादचिह्नानि पश्यामः चेत् ज्ञायते यत् एकः एव चोरः खलम् आगत्य धान्यम् अपहृतवान् इति। परन्तु एतावन्तं भारम् एकः एव उन्नेतुं न शक्नोति। अतः स्पष्टं यत् भवान् एव तस्य साहाय्यं कृतवान् इति। युक्तं खलु मम वचनम् इति। अहं कस्यापि साहाय्यं न कृतवान् इति उक्तवान् ईश्वरः। तथापि वेङ्कटेशः तस्मिन् वचने न विश्वसितवान्। तदा खिन्नः ईश्वरः, अहो, अहं साहाय्यं न कृतवान् इति बहुधा वदामि चेदपि भवान् मयि न विश्वसिति खलु इति वदन् अनतिदूरे वृषभयोः कृते आहारं यच्छन्तं रङ्गनाथं पश्यन्, अन्यस्साहाय्यं विना कथं महती धान्यगोणीम् उन्नीय नीता इति पुत्रमेव पृच्छतु भवान् इति उक्तवान्। किं मम पुत्रः एव धान्यगोण्याः अपहर्ता इति स्वगतं वदन् आश्चर्यं च अनुभवन् पुत्रं पृष्टवान् वेङ्कटेशः। धान्यगोणीम् उन्नेतुं कः भवतः साहाय्यं कृतवान्, सत्यं वदतु इति। अहम् एव चोरः इति पिता ज्ञातवान् इति मत्वा रङ्गनाथः लज्जितः अभवत्। सः लज्जामिश्रितस्वरेण पितरम् उक्तवान्, कोऽपि साहाय्यं न कृतवान्। अहं स्वयमेव गोणीम् उन्नीय मम पृष्ठे स्थापयित्वा नीतवान् इति। एतत् श्रुत्वा वेङ्कटेशः आश्चर्यचकितः सन्, माषस्य गोणी भारयुक्ता भवति। द्वाभ्याम् अपि या कष्टेन एव उन्नेतव्या भवति तादृशीम् अहम् एकः एव उन्नीय नीतवान् अस्मि इति वदति खलु भवान्? तर्हि
इदानीम् अपारं गोणीं पुनः एकवारम् उन्नीय दर्शयतु इति उक्तवान्। तदा रङ्गनाथः एकां गोणीं लीलया उन्नीय पृष्ठभागे वहन् एकवारं कलस्य प्रदक्षिणं कृत्वा पुनः पितुः पुरतः स्थापितवान्। तदा वेङ्कटेशः आश्चर्येण पुत्रं पश्यन् उक्तवान्, रङ्ग, गच्छतु, आपणं गत्वा एतां गोणीं विक्रीय आगच्छतु इति। पितुः वचनं श्रुत्वा विचलितः रङ्गनाथः अधोमुखः भूत्वा इतस्ततः दृष्टवान्। तदा पिता पुत्रस्य स्कन्धे प्रीत्या हस्तं स्थापयन्, भोः, अहं सत्यं वदामि, असाधारणबलं यत् भवता प्रदर्शितम् अस्ति, तदर्थं मम बहुमानम् इदम् अल्पम् इति उक्तवान्। पितुः वचनं श्रुत्वा रङ्गनाथः सन्तोषेण ततः गतवान्। तदा वेङ्कटेशः ईश्वरम् उद्दिश्य, भोः ईश्वर, अत्याश्चर्यकरीं एतां घटनां भवान् अपि दृष्टवान् खलु इति पृष्टवान्। तदा ईश्वरः मन्दहासपूर्वकम् उक्तवान्, स्वामिन्, न केवलं यत् इदानीं प्रवृत्तं तत्, अपि तु ह्यः रात्रौ प्रवृत्ताम् एतादृशीम् एव घटनाम् अपि दृष्टवान् अस्मि इति। एवं परं चौर्यं दृष्ट्वा अपि किमपि न जानामि इति किमर्थम् असत्यम् उक्तवान् भवान् इति आश्चर्येण पृष्टवान् वेङ्कटेशः। श्रीमन्, मया ह्यः चौर्यं न दृष्टम् एव, अतः एव उक्तं चौर्यं न जानामि इति। भवतः पुत्रेण यत् कृतं तत् चौर्यं न इति मम अभिप्रायः। भवतः पुत्रः अलसः न, सः तु श्रमशीलः इति उक्तवान् ईश्वरः। तदा वेङ्कटेशः उक्तवान्, सत्यं, मम पुत्रः श्रमशीलः इत्यत्र नास्ति एव सन्देहः। उषः काले एव उत्थाय सः गोष्ठं सम्मार्जयति, वृषभयोः कृते तृणादिकं च ददाति, अनन्तरं किमपि खादित्वा केदारं गच्छति, तत्र कार्यं कृत्वा सायं गृहम् आगच्छति। प्रतिदिनम् अपि बहुधा परिश्रमं करोति सः, परन्तु एतादृशः सः किमर्थं चौर्यं करोति इति एव आतङ्कः मम इति। स्वामिन्, किम् आतङ्केन? भवान् चिन्तयतु, एतादृशः पुत्रः किमर्थं चौर्यं करोति इति। पुत्राः यदा प्राप्तवयस्काः भवन्ति तदा तेषां जीवने वित्तस्य आवश्यकता उद्भवति एव। ज्येष्ठाः इदं न जानन्ति चेत् चौर्यमार्गेण द्रव्यं प्राप्तुं प्रयत्नम् आरभन्ते। यदि रङ्गनाथः अन्यगृहे चौर्यं कृतवान् स्यात् तर्हि एतावता ग्रामे भवतः महान् अपमानः अभविष्यत्। अतः पुत्रः गृहस्य धान्यगोणीम् एव विक्रीतवान् यत् अन्यगृहे चौर्यं न कृतवान् यत् तत् भवतः सौभाग्यमेव इति। तदा वेङ्कटेशः स्वस्य प्रमादम् अवगत्य तस्मिन् एव दिने स्वस्य व्यवहारं परिष्कृतवान्। अनन्तरकाले रङ्गनाथेन चौर्येण धनं प्राप्तव्यम् एव न अभवत्। कथा समाप्ता।